इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी आगामि सप्ताहे थाईलैंड श्रीलंका देशयोः यात्रायै गमिष्यति। अत्रान्तरे बैंकॉक नगरे षष्ठे बिम्स्टेक शिखर सम्मेलने भागं भजिष्यति। सहैव कोलंबो नगरे शीर्ष नेतृत्वेन सह द्विपक्षीय वार्तामपि साधयिष्यति। विदेश मंत्री डॉक्टर एस जयशंकरः अद्य प्रोक्तवान् यत् भारतदेशः पाकिस्तानदेशे अल्पसंख्यकजनैः सह जायमानः दुर्व्यवहारः सावधानतया अवलोकयति। सहैव एतं प्रकरणम् अन्ताराष्ट्रियस्तरेऽपि समुत्थापयति। षोडश शताब्द्याः राजपूत शिरोमणिं राणा सांगा इत्यमुं विरुध्य समाजवादी पार्टीति दलस्य सांसदेन कृतां टिप्पणीमालक्ष्य राज्यसभायां कोलाहलः सञ्जातः। म्यांमार देशे अद्य समागत भूकम्पाभ्यां केषांचित् जनानां मृत्युः सम्भाव्यते। बैंकॉक नगरेऽपि तीव्रकम्पः अनुभूतिमागतः। ऑस्ट्रेलिया देशस्य प्रधानमन्त्री एंथनी अल्बनीज़ इत्येषः मई मासस्य तृतीय दिनाङ्कात् सामान्य निर्वाचनं भविष्यति इत्यघोषयत्। अपि च टेनिस क्रीडायां नोवाक जोकोविच एटीपी मास्टर्स 1000 इत्यस्याः क्रीडायाः उपान्त्यचक्रे प्रविश्य प्राचीनतमः क्रीडकः भूत्वा ऐतिह्यं विरचितवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी आगामि मासस्य तृतीय दिनाङ्कादारभ्य थाईलैंड श्रीलंका देशयोः यात्रायां भविष्यति। स्वयात्रायाः प्रथमे चरणे श्रीमोदी थाईलैंड देशेन समायोजिते षष्ठे बिम्स्टेक शिखर सम्मेलने भागग्रहणार्थं द्विदिवसीय यात्रायै बैंकॉक नगरं गमिष्यति। अस्माकं संवाददात्रा विज्ञापितं यत् अस्य शिखर सम्मेलनस्य विषयः अस्ति बिम्स्टेक समृद्धिः मुक्तं चास्ति इति। श्रीमोदिनः एषा यात्रा थाईलैंड देशस्य प्रधानमन्त्रिणः पेटोंगटार्न शिनावात्रा इत्यस्य आमन्त्रणे भवति। एषा तस्य तृतीया थाईलैंड यात्रा भवति। अस्मिन् सत्रे बिम्स्टेक नेतृभिः बिम्स्टेक रूपरेखायां सहकार्यं वर्धयितुं विविध संस्था तथा क्षमता निर्माण उपायानां विषये चर्चाः भवितुमर्हन्ति। अस्याः यात्रायाः अनन्तरं श्रीमोदी आगामि मासस्य चतुर्थ दिनाङ्कात् त्रिदिवसीय राजकीय यात्रायां श्रीलंका देशं गमिष्यति। श्रीलंका देशस्य राष्ट्रपत्युः अनुराग कुमार दिशानायकेत्यस्य निमन्त्रणे प्रधानमन्त्री राष्ट्रपति दिशानायकेन सह चर्चां करिष्यति। विदेश मंत्री डॉक्टर एस जयशंकरः अद्य प्रोक्तवान् यत् भारतदेशः पाकिस्तानदेशे अल्पसंख्यकजनैः सह जायमानः दुर्व्यवहारः सावधानतया अवलोकयति। सहैव एतं प्रकरणम् अन्ताराष्ट्रियस्तरेऽपि समुत्थापयति। लोकसभायां कस्यचन प्रश्नस्य उत्तरप्रदानसमये डॉक्टर जयशंकरः अवदत् यत् संयुक्तराष्ट्रमानवाधिकारपरिषदि भारतीयप्रतिनिधिना एतस्मिन् विषये सम्यक् प्रकाशितम्। तेनोक्तं यत् पाकिस्तानदेशे मानवाधिकाराणां हननम्, अल्पसंख्यकजनानाम् उत्पीडनं, लोकतान्त्रिकमूल्यानां चापमानम् इत्यत्रयाः नीतयः सन्ति। अन्यस्य कस्यचन प्रश्नस्य उत्तरं प्रददन् विदेशमन्त्री प्रोक्तवान् यत् नवदिल्ली बांग्लादेशे अल्पसंख्यकजनानां कल्याणार्थमपि दृष्टिं संस्थापयति। समाजवादी पार्टीति दलस्य सांसदेन रामजी लाल सुमनेन षोडश शताब्द्याः राजपूत राजानं राणा सांगा इत्यमुं विरुध्य कथिताः आपत्तिपूर्ण टिप्पण्यः आलक्ष्य कोलाहलम् अभवत्, येन अद्य मध्याह्नपर्यन्तं राज्यसभा स्थगिता जाता। पुनः कार्याचरणस्य आरम्भानन्तरं सदस्याः विषयम् उत्थाप्य समाजवादी पक्षस्य नेतारं स्वटिप्पण्याः कृते क्षमायाचनां कर्तुम् आग्रहं कृतवन्तः। राज्यसभाध्यक्षः जगदीप धनखडः उक्तवान् यत् राष्ट्रनायकानाम् अपमानं न कर्तव्यम्। सदस्याः एतादृशानां महापुरुषाणां विषये टिप्पणीं कुर्वन्तः अतीव संवेदनशीलाः भवेयुः।
Rana Sanga was such a venerable figure. He lost his one hand, he lost his one leg, he lost half of his body fighting valiantly. We have heroes all over. We have Shivaji, we have Rana Sanga, we have Maharana Pratap, we have Birsa Munda. I would therefore want this house to unanimously endorse that as members of this house, we will maintain highest rectitude. संसदीय कार्याणां मन्त्री किरेन रिजिजुः सदस्येभ्यः आग्रहं कृतवान् यत् ते अध्यक्षस्य निर्देशानाम् आदरं कुर्वन्तु। राणा सांगा को लेकर के जो वक्तव्य दिया, अगर यहाँ से हटा भी दिया, वो बाहर सोशल मीडिया और न्यूज में तो वो तो बिल्कुल चल रहा है और सुन के किसी को कैसे मंजूर होगा जो भाषा और जिस लहजे में माननीय सदस्य जी ने राणा सांगा के बारे में बोला है। इसलिए मैं आपके बात को सहमत करते हुए मेरा तरफ से ये दरखास्त है, आप भी खुले तौर पर ऐसे स्टेटमेंट का खंडन कीजिए। केन्द्रीय मन्त्री पीयूष गोयलः अपि समाजवादी पक्षस्य नेतुः वचनं निन्दनीयम् इति उक्तवान्। विपक्षस्य नेता मल्लिकार्जुन खड़गेऽपि देशस्य कृते प्राणाहुतिं कृतानां सर्वेषां जनानां सम्मानं करणीयम् इति उक्तवान्। सः तु अवदत् यत् संसद भवने आक्रमणं कृत्वा विधेः उल्लङ्घनं नोचितम्। आप जो बातें कही राणा सांगा के बारे में, राणा प्रताप जी के बारे में, उन सबका हम सम्मान करते हैं। दूसरी बात मैंने ये कहा कि कोई बात का आपको और उनमें मतभेद है तो इसका मतलब ये नहीं किसी का घर जलाओ, किसी के घर के ऊपर बुलडोजर लगाओ। कोलाहलस्य मध्ये उपाध्यक्षः सदनं मध्याह्न 12:00 स्थगितवान्। राणासांगा इत्यस्य विषये कथिताः आक्षेपार्ह टिप्पण्यः अपि लोकसभायाम् उत्थापिताः। कोलाहलपूर्णदृश्यानां मध्ये लोकसभा अपराह्न 2:00 स्थगितम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। म्यांमार देशे अद्य 7.7 तथैव 6.4 रिक्टेयर मानेन समागताभ्यां भूकम्पाभ्यां केषाञ्चित् जनानां मृत्युः सम्भाव्यते। सांगाइंग क्षेत्रस्य समीपे केन्द्रितेन भूकम्प मण्डलानगरस्य प्रतिष्ठितः अवा इति सेतुबन्धः पतितः। सहैव इरावदी नद्याः समीपे स्थितानां बहूनि भवनानि च विनष्टानि। थाईलैण्ड देशस्य राजधान्याः बैंकॉक नगरात् प्रायः 900 किलोमीटर मितं यावत् दूरेऽपि सशक्तं भूकम्पनम् अनुभूतम्, येन जनाः स्वगृहाणि परित्यज्य बहिरागन्तुं बाधिताः अभवन्। थाईलैण्ड देशस्य प्रधानमन्त्रिणा पेन्टोंगटार्न सिनावात्रा इत्यमुना आपत्कालस्थितिः समुद्घोषिता। थाईलैण्ड देशस्य आपन् निवारण विभागेन प्रोक्तं यत् भूकम्पः देशस्य प्रायः सर्वेषु प्रदेशेषु अनुभूतः। पश्चिम बंगाल मणिपुर प्रदेशयोः अपि भूकम्पस्य प्रभावः अनुभूतिमागतः। ऑस्ट्रेलिया देशस्य प्रधानमन्त्री एन्थनी अल्बनीजः इत्येषः देशे वर्षेऽस्मिन् मई मासस्य 3 दिनाङ्कात् सामान्य निर्वाचनं भविष्यति इत्यघोषयत्। श्री अल्बनीज इत्यनेन संसद भवनस्य वार्ताहर सम्मेलने एतद् उद्घोषितम्। निर्वाचने मुख्य संघर्षः प्रधानमन्त्री अल्बनीज इत्यस्य लेबर दलस्य अथ च मुख्य प्रतिपक्ष नेतुः पीटर डटन इत्यस्य रूढिवादी गठबन्धनयोः च मध्ये भविष्यति। टेनिस क्रीडायां नोवाक जोकोविच एटीपी मास्टर्स 1000 इत्यस्याः क्रीडायाः उपान्त्यचक्रे प्रविष्टः। प्राचीनतमः क्रीडकः भूत्वा मियामी ओपन क्रीडायाः ऐतिह्यं विरचितवान्। तेन रोजर फेडर इत्यमुम् अतिक्रम्य इदं कीर्तिमतं विरचितम्। रोजर फेडर इत्यनेन ऊनविंशत्यधिक-2000 तमे वर्षे 7 मासाधिक-37 वयसि इंडियन वेल्स तथा मियामी ओपन क्रीडायाः अन्तिमचतुष्टये प्राप्तमासीत्। सप्तमं मियामी ओपन उपाधिम् अन्विष्यमाणः जोकोविचः अधुना अद्य रात्रौ भारतीय मानक समयानुसारि 12:30 बल्गेरिया देशस्य ग्रिगोर दिमित्रोव इत्यमुं सम्मुखीकरिष्यति इति वार्ताः।